Chapter 13, Sloka 14. Sarvendriyagunabhasam, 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 Sarvendriyavivarjitam, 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 Sarvendriyagunabhasam, Sarvendriyavivarjitam, सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं असक्तं सर्वभृच्चैव असक्तं सर्वभृच्चैव असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च निर्गुणं गुणभोक्तृ च निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्चैव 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 निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.